नो मित्रः संवरुणः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मा भवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तक्षीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवक्षसम् आदस्सहुंहिकाय उपनिषदं व्याख्यास्यामः पञ्चस्वरिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं तामहासहुंहिता इत्यासक्षते अदादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशस्सन्धिः वायुस्सन्धानम् इत्यदिलोकम् अथादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदिज्यौतिषम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्तेवासुत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्तानम् इत्यदिविद्यम् अथादिप्रजम् मातापूर्वरूपम् शिरोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्तानम् इत्यधिप्रजम् अथाध्यात्मम् अतराभरणपूर्वरूपम् उत्तराभरणोत्तररूपम् वाक्सन्धिः जिह्वासन्तानम् इत्यध्यात्मम् इति मामहासहुंहिताः य एव वेदामहासहुंहिता व्याख्याता वेद सन्दीयते प्रजया पशुभिः ब्रह्मवक्षसेन अन्नाद्येन सुवर्ग्येन लोकेन यश्चन्दसां वृषभो विश्वरूपः छन्दोऽभ्यो अमृतात् सम्बभूव अमेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुभं ब्रह्मणकोशोऽसि मेधया विहितः सुधं मे भूमाय अहन्दीविकन्वाना उर्वाणा श्रीरमात्मनः वासागुंसि मम कावस्य अन्नपाने रससर्वदा ततो मे श्रियमावः रोमसां मधुभिस्सह स्वाहा आवायन्तु ब्रह्मचारिणः स्वाहा यशो जनेतानि स्वाहा श्रेयान्वक्षसोषाणि स्वाहा कन्भावः प्रवितानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रशाखे निपकाकं द्वयुरुजे स्वाहा यदा भक्प्रवतायन्ति यदा माता अहर्जरम् एवं मां ब्रह्मचारिणः
मातरायन्तु सर्वतः स्वाहा प्रतिमेषु विप्रमाभद्यस्व भूर्भुवस्सु परिदिवायेदातिस्रो व्याहृतयः आसामुहस्मैदाञ्जदुक्तिं महासमस्य प्रवेशयते महैति तद्ब्रह्म स आत्मा अंगाम्यन्या देवता भूमिर्दिवा अयं लोकः भुवैत्यन्तरिक्षं सुवरित्यसौ लोकः महैत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिरिमा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्महीयन्ते भूरिरिमाक्षः भुव इति सामानि सुवरिति यजो गुंसि मह इति ब्रह्म ब्रह्मणा भाव सर्वे महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नो अन्नेन वाव सर्वे प्राणा महीयन्ते आवायेताश्चतस्रस्य दुष्टाः शतस्रस्रो व्याहृतयः आयो वेद स वेद ब्रह्म सर्वेऽस्मै देवा परिमा वहन्ति स एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण दालुके य एषस्तन इवा बलं पदे हेन्द्रयोनिः यत्रासौखे शान्तो विभक्तते व्यमोक्षशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुव इत्यादित्ये मह इति ब्रह्मणि आनादिस्वाराज्यम् आनादिमनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आहारशरीरं ब्रह्म सत्यात्मप्राणायामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास पृथिव्यन्तरिक्षं दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अधाध्यात्मम् प्राणो व्यानो बाणमुदानः समानः चक्षुश्रोत्रं मनो वाक्तग त्वत्सर्वमागुं जगुस्नावास्ति मर्या एतदधि विषाय ऋषिरवोचत् पान्तं वा इदं सर्वं पान्तेनैव पान्तगुशृणोतीति ओमिति ब्रह्म ओमितीदं सर्वम् ओमित्येतदनुरुद्धस्मवाप्यो श्रावयेत् या श्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति सहस्राणि सगुंसन्ति ओमित्यध्वर्यो प्रतिगर्हं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतञ्च स्वाध्याय प्रवचने च सत्यञ्च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च दमस्य स्वाध्याय प्रवचने च
समस्य स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अरितयस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजासस्वाध्याय प्रवचने च प्रजनस्य स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवचारादीदरः तप इति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने ये वेदि नागो मौद्गल्यः तद्धितवः अहं वृषर्षिरेरिव कीर्तिवृष्टङ्गरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि त्रिविणपुंसवत्ससं सुमेधा अमृतोक्षितः इति त्रिसङ्कोर्वेदानुवचनम् वेदमनोचाचार्यो देवासिरमनुशास्ति सत्यं वद धर्मं जर स्वाध्यायः महाप्रमदः आचार्याय प्रियन्दनमाहृत्य प्रजानन्दं माव्यहत्सेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यम् उदलान्न प्रमदितव्यं भोज्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृखाद्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सानि कर्माणि आदिदेवयानि नोमितराणि यान्यस्माकं सुसरितानि तानि त्रयोपास्यानि नोमितराणि एकेशास्मश्रेया पुंसो ब्राह्मणाः तेषां दयादनेन प्रस्वजितव्यं श्रद्धया देयम् अश्रद्धया देयं स्त्रिया देयं प्रिया देयं प्रिया देयं संविदा देयं अतयति ते कर्मविचिकित्सा वृत्तविचिकित्सा भास्यात् वेदत्र ब्राह्मणाः सम्मर्दिनः विरुक्ताः युक्ताः अलोक्षा धर्मकामास्युः यथा ते तत्र वर्धेरन्यं तथा तत्र वर्धेताः अगाध्यादेषु ये तत्र ब्राह्मणाः सम्मर्दिनः युक्ताः युक्ताः अलोक्षा धर्मकामास्युः यथा ते तेषु वर्धेरन्यं तथा तेषु वर्धेताः एषः देशः एष उपदेशः एषा वेदोपनिषत् एषदनुशासनम् एवमुपादितव्यम् एवं वैदतुपाख्यं सन्नो मित्रः संवर्णः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्नोऽमावीत् तद्भक्तारमावीत् आवीत् भक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदा नो विवरो तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदहितमुगायां परमे व्योमन् सोऽसुते सर्वान् कामान्तः ब्रह्मणा विभज्यते तस्मात् पायेत
तस्मादात्मन आकाशसम्भूतः आकाशात् वायुः वायोरग्निः अग्निरापः अद्य पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नो अन्नात् पुरुषः स वा एष पुरुषोऽन्नसमयः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश्य पृथिवी गुस्विदाः अतो भन्नेनैव जीवन्ति अलैनरभियञ्जन्ततः अन्नभुङ्गिभूतानां ज्येष्ठो तस्मात् सर्वमुच्यते सर्वं वेदैर्नमाप्नुवन्ति ये अन्नं ब्रह्मोपासते अन्नभुङ्गिभूतानां ज्येष्ठो तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्येन वर्धन्ते अद्यथेच्छितभूतानि तस्मादन्नं तदुच्यते इति तस्मात् वा एतस्मादन्नरसमयात् अन्योऽन्तरात्मा प्राणमयः तेनैष पूर्णः वा एष पुरुषविद एव तस्य पुरुषविदः अन्वयं पुरुषविदः तस्य प्राण एव शिरः यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाशः पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवस्कये प्राणो हि भूतानामायुः तस्मात् सर्ववायुमुच्यते सर्वमेव स आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् वायुमुच्यते इति तस्यैष एव शरीरात्मा यः पूर्वस्य तस्मात् वा एतस्मात् प्राणमयात् अन्योऽन्तरात्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदः अन्वयं पुरुषविदः तस्य यजुरेव शिरः दक्षिणः पक्षः सामोत्तरः पक्षः आदेशात्मा अतर्वाङ्गिर्गतक्षं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसातः आनन्दं ब्रह्मणो विद्वान् यः पूर्वस्य तस्मात् वा एतस्मात् मनोमयात् अन्योऽन्तरात्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदः अन्वयं पुरुषविदः तस्य सदैव शिरः दक्षिणः पक्षः अद्यमुत्तरी शरीरे मां मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात्